तुमन्या को श्वानिदेव सवितर्तुरितानि परासुव यद्भद्रं तन्म आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् नित्रयं श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यगुणो विजयते तराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकाध्याय पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः सर्वेभ्यः भवत् शुभोदय। श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमः आम्। तत्र एकसप्ततितमः पाठः गतपाठः प्रवृत्तः अभूत्। तत्र विचारः चरति स्म। क्विप्च इत्येव सिद्धे। क्षणमेकम्। न भ्रूतेषु क्विप् इत्यत्र उक्तं यत् एषः क्विप् तु क्विप् च इत्यनेन सूत्रेणैव सिद्धः सम्भवति। तथापि ब्रह्मभ्रूणवृत्रेषु क्विप् इति सूत्रं किमर्थमिति चेत् नियमार्थं सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। तर्हि कोऽसौ नियमः इति चेत् तत्र उक्तं ब्रह्मादिष्वेव नाम ब्रह्मादिषु उपपदेषु एव एषः क्विप् अपेक्षितः। पुनश्च हन्तेरेव हन् धातोः एव एषः क्विप् अपेक्षितः। किञ्च भूते एव भूतकाले एव एषः क्विप् अपेक्षितः। किञ्च ब्रह्मादिषु हन्तेः भूते अन्यः कोऽपि प्रत्ययः नापेक्षितः क्विप् एव अपेक्षितः इति चतुर्विधः अत्र नियमः क्रियते इति काशिकायाम् उक्तम्। परन्तु ब्रह्मादिष्वेव अपि च क्विप् एव इति द्विविधः नियमः अत्र भवति इति भाष्ये उक्तम् अस्ति इति च तत्र अस्माभिः दृष्टम्। ततः तत्र अग्रिमं सूत्रम् अस्माभिः पठितं सुकर्मपापमन्त्रपुण्येषु क्रियः इति। सौ कर्मादिषु च उपदेशो क्रियः क्विप् स्यात् इति अर्थः अस्य दृष्टः। अत्र त्रिविधः नियमः भवति इत्युक्तम्। अ, यथा पूर्वं तत्र त्रिधः नियमः दृष्टः सः एव नाम तत्र सुकर्मादिषु उपपदेष्वेव इति अपि च क्रियधातोः एव इति अपि च भूते एव इति तत्र दृष्टम्। ततः अस्माभिः सुकृत् कर्मकृत् पापकृत् मन्त्रकृत् पुण्यकृत् इति तत्र पठितं। किञ्च क्विब् एव इति नियमात् कर्म कृतवान् इत्यत्र अण न भवति इति नियमः तत्र भवति। अतः अत्र अण न भवति। क्रियः एव इति नियमात् मन्त्रम् अधीतवान् इति मन्त्राध्यायः अत्र क्विप् न भवति। कुत्र मन्त्राध्यायः इत्यत्र। भूते एव इति नियमात् मन्त्रं करोति करिष्यति वा इति विवक्षायां क्विप् न भवति इति तत्र विस्तरेण पठितं। स्वादिष्वेव इति नियमाभावात् नाम स्वादिषु एव नाम एते सूत्रैः पठिताः के सुकर्मपापमन्त्रपुण्यादयः इति एषः नियमः नास्ति। तन्नियमं विहाय लक्ष्यानुरोधेन अन्यत्
अन्यः त्रिविधः नियमः अत्र स्वीक्रियते स्वादिष्वेव इति नियमः नास्ति इति कारणात् स्वादिभिन्नेषु उपपदेषु सत्सु अपि तत्र शास्त्रकृत् भाष्यकृत् इत्यादि निरूपणानि सिद्धानि भवन्ति। एतावान् विषयः गते पाठे अस्माभिः पठितः मान्याः। एषः अस्माकं क्रमे एकसप्ततितमः पाठः पूर्वकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। इदानीं तावत् द्वासप्ततितमः पाठः अस्माकं क्रमे आरब्धः भवति। मन्ये गते पाठे पठितः विषयः भवतां स्पष्टः स्यात्। तथा कोऽपि यदि तत्र प्रश्नः जिज्ञासा वा स्यात् तर्हि वयं विचारयितुं शक्नुमः। अस्तु, तर्हि अग्रिमं सूत्रम् अधुना वयं यत् पठामः तदस्ति सोमे सुञः इति। सोमे इति सप्तमी विभक्त्यन्तं पदं भवति। उपपदसप्तमी एषा उपपद परिचायिका सप्तमी इत्यर्थः। सुञः इति तु पञ्चम्यन्तं भवति। ब्रह्म भ्रूणवृत्रेषु क्वित्यतः क्वित्यनुवर्तते। कर्मणि हनः इत्यतः कर्मणि इति किञ्च धातोः प्रत्ययः परश्च भूते एते अधिकाराः अन्यत्र सम्बद्धाः भवन्ति। क्षणमेकम्। तर्हि सूत्रस्य कः अर्थः इति चेत् सोम इति कर्मरूपम् उपपदं यदा भवति तदा भूतकालार्थे सुञः सु इति धातुः एकः भवति। शून्य अभिशवे इत्यादयः तस्य अर्थाः भवन्ति। तस्मात् धातोः अत्र क्विप् इति प्रत्ययः भवति इति। तर्हि उदाहरणम् अत्र साधनीयं सोमसुत् इति। हम्म, पश्यन्तु सोमे कर्मण्युपपदे भूते सुनोतेः स्वादिगणस्य एषः धातुः अस्ति शून्य अभिशवे। क्विप् इत्यर्थः क्विप् इति प्रत्ययो भवति इति। तर्हि सोमं सुतवान् इति नाम सोमरसविशेषेण अथवा सोम वल्लरीविशेषेण तत्र सुतवान् नाम यागं कृतवान् इति तत्र अस्य विग्रहः सम्भवति। अतः तत्र सोम इति उपपदे सति सुधातोः क्विप् क्विपः सर्वलोपः ततः ह्रस्वस्य पितिकृति तुक् इत्यनेन तुगागमः भवति तुकः त इति अवशिष्यते। सोम सुत् इति रूपं तत्र साधयामः। सोमसुत सोमसुतौ सोमसुतः इत्येवं प्रकारेण अत्र रूपं सिद्धं भवति मान्याः। क्षणमेकम् अस्य धातोः यद्यपि अभिषवार्थः तु अस्ति एव तथापि सकृत् पश्यामः। शून्य अभिषवे स्वादिः इत्येव अस्ति खलु। स्नपनपीडन स्नान सुरासन्धानाम् एवम् अन्ये अर्थाः बहवः सन्ति अस्य। तर्हि अत्र अन्यः कः विशेषः ग्रन्थकारेण उच्यमानः अस्ति तम् अपि पश्यामः। चतुर्विधः अत्र नियमः क्रियते इति काशिकायाम् अत्र चतुर्विधः नियमः उक्तः अस्ति। तर्हि चतुर्विधनियमः कः? प्रथमः तदेव यथा चत्वारः नियमाः पूर्वं परिगणिताः तद्वदेव। नाम प्रकृते सोमे इति उपपदे सत्येव सुयधातोः क्विप् भवेत्। पुनः सोमे उपपदे सुयधातोः एव क्विप् भवेत्। सोमे उपपदे सुयधातोः भूते एव क्विप् भवेत्। सोमे उपपदे सुयधातोः भूते क्विप् एव भवेत् इति नियमार्थम् एतत् सूत्रमस्ति। अन्यथा तु क्विप् च इत्यनेनापि सिद्धिः भवितुमर्हति खलु इति। अपि च
एवमेव चतुर्विधः नियमः उत्तरसूत्रे अपि, नाम इतः परम् अग्रिममेव सूत्रम् अस्माभिः एकनवतितमं यत् पठिष्यते तत्रापि एवं चतुर्विधः नियमः ज्ञातव्यः, सूत्रस्य सार्थक्यं च अवगन्तव्यम्, अन्यथा क्विप् च इत्यनेनैव खलु सर्वं सिद्ध्येत् इति अस्ति अत्र विशेषः। किम् एषः एतावान् विषयः भवतां स्पष्टः वा मान्यः? आम् महोदय, महोदय एकवारं तत्र पुनः चतुर्विधः नियमः वदति एकवारम्। हा, तदेव। नाम सोमे इति उपपदे एव सूञ्धातोः क्विप् भवति इति प्रथमः नियमः। सम्यक्। अस्तु ततः सोमे उपपदे सूञ्धातोः एव क्विप् भवतु इति द्वितीयः नियमः। हा धातु, ओके अस्तु। पुनः सोमे सूञ्धातोः क्विप् भूतकाले अर्थे एव भवतु इति तृतीयः नियमः। भूतकाले चतुर्थः। सोमे सुयधातोः क्विप् भूतकाले, हा, सोमे सुयधातोः भूतकाले क्विप् एव भवति इति चतुर्थः नियमः। अस्तु अस्तु अवगतं महोदय। उपपदस्य अनिवार्यता, धातोः अनिवार्यता, कालस्य अनिवार्यता, प्रत्ययस्य च अनिवार्यता, एते चत्वारः ग्राह्याः: उपपदं, अस्तु धातुः, कालः, प्रत्ययश्च, एतेषाम् अनिवार्यता तावदेव। स्पष्टं खलु? आम् आम् स्पष्टमस्ति। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रमस्ति अग्नौ च। क्षम्यतां क्षम्यतां, तत्र पूर्वं तु कृयः अस्ति, अधुना तु सूयः अस्ति। त्वयः तत्रापि त्रिविधः, तत्र त्रिविधः एव नियमः लक्ष्यानुरोधे। अस्तु, चतुर्थः कः नास्ति, कः नियमः तत्र नास्ति? सु इत्यादीनि उपपदानि एव भवेयुः इति नियमः नास्ति, अतएव हम्म। भाष्यकृत्, शास्त्रकृत् इत्यादीनि अस्तु अस्तु आम् आम् अन्यानि रूपाणि अपि सिद्धानि भवन्ति इति अस्ति। सत्यं तत्र उपपदनियमः नास्ति तत्रापि। उपपदनियमः नास्ति। अस्तु, परन्तु सूत्रे तु उक्तं किल, सुकर्म पाप मन्त्र अन्येषु कुर्यः इति उक्तत्वात् तेषामेव भवति इति अवगम्यते। पुनः तत्र भाष्यकारः वदति तत्र सुवादि एषु एषु नियमाभावात् इति उक्तत्वात्। तल्लक्ष्यानुरोधेन, हम्म, अस्तु अस्तु। लक्ष्यानुरोधेन सम्भवति तत्, नाम कतिविधः नियमः स्वीकरणीयः, कश्च त्याज्यः इत्येव। ओके अस्तु महोदय, अस्तु। तथा अग्नौ चेः इत्यस्ति। अग्नौ इति सप्तमी विभक्तेः एकवचनं, चेः इति पञ्चमी विभक्तेः एकवचनं। चिय चयन इति धातुः एकः अस्ति खलु, सः अत्र स्मर्तव्यः। अग्नौ इति तद् उपपदसप्तमी अस्ति, अतः अग्नीति उपपदे। अत्रापि अनुवृत्त्यादिकं सर्वं पूर्वदेव भवति। तर्हि सूत्रस्य अर्थः भवति, पश्यन्तु अत्र अग्नौ कर्मणि, नाम तत्र कर्मणि हनः इत्यतः कर्मणि इत्यनुवर्तते खलु, नाम अग्निः इति यदा कर्मपदं भवति किञ्च उपपदं भवति, तत्र उपपदं सप्तमी स्थम् इत्यनेन उपपदम् इति अर्थः लभ्यते खलु। अग्निशब्दः उपपदं च यदा भवति, कर्मकारकं च यदा भवति, भूतार्थवृत्तेः चिनोतेः, नाम चि धातुः यदा भूतार्थवृत्तिः भवति, अर्थात् भूतकालवाचकः यः चि इति धातुः, सः, एषः अर्थः भूते इत्यनेन लभ्यते। चिनोतेः धातोः, नाम चिय धातोः, धातुः इति अधिकारः अस्ति। क्विप् इति प्रत्ययः भवति, प्रत्ययः इति अधिकारः अस्ति, स च धातोः परः भवति, परश्च इति अधिकारः अस्ति। अतः पश्यन्तु कथं पाणिनेः तद् यन्त्रम्, अनुवृत्तिः, अधिकाराः सर्वे आयान्ति, ततः सूत्रार्थं कुर्वन्ति। अग्निचित् इत्यस्ति। हम्म, तर्हि तदेव अग्निं चितवान्, नाम अग्नेश्चयनं कृतवान् इति अर्थः।
कश्चन याज्ञिकः यज्ञ यज्ञादिकर्म हेतवे अग्निचयनं कृतवान् इति भावः। तर्हि अत्र अग्नि इति कर्मण्युपपदे ची धातोः क्विप् भवति, तस्य सर्वलोपः भवति। ह्रस्वस्य पिति कृतोः तो आगमः भवति, विभक्तिकार्ये कृते अग्निचित् अग्निचितो अग्निचितः इत्यादीनि रूपाणि भवन्ति। अत्रापि चतुर्विधः नियमः इति पूर्वमुक्तं खलु, यत् उत्तरसूत्रेऽपि, तर्हि तदेव अग्निः। अग्नि इति उपपदे एव चीय धातोः क्विप्, अग्नि उपपदे सति चीय धातोः एव क्विप्, अग्नि उपपदे सति चीय धातोः क्विप् भूतकाले एव, अग्नि इति उपपदे सति चीय धातोः भूतकाले क्विप् एव। एवं चतुर्विधः नियमः अत्र अवगन्तव्यः। स्पष्टं वा मान्यः? महोदय तत्र अत्रापि छि धातोः कृते एव अस्ति। अस्तु। आम् पृथक्तया एकस्य शब्दस्य कृते एव आम्, कृतवान् अस्ति। उपपदं परिवर्तितम् हम्म। एकसूत्रकरणेन तु क्लेशः स्यात्। हा अस्तु। छि सर्वेषां तु न भवति न अ, सोमसु उपपदभेदः अस्ति। उपपदभेदः अस्ति। अस्तु अस्तु, एकस्य शब्दस्य कृते कृतं। तथा मन्ये। हा। अपि च महोदय तत्र एतत् एषः पुट न एतत् पुटं संख्या अष्टम अस्ति वा किम् अस्ति तत्र उपरि यत् पुटसङ्ख्या एकाशीतिः। एकाशीतिः। ओ अष्टसङ्ख्या अस्ति वा तत्र न तत्र। अष्ट एकम्। अस्तु अस्तु। अस्तु। अष्ट एवं लिख्यते एवं। हा तत्र पुरातनं भासते। अधुना आ, तु अष्ट एवं न लिख्यते किल। अधुना तु अष्ट भिन्नरीत्या लिख्यते। संस्कृतेन अष्ट वस्तुतः एतत् प्रसिद्धमेव अस्ति, भिन्नरीत्या न, अहमपि न जानामि भिन्नरीत्या कथं लिखन्ति इति। न अष्टसङ्ख्या तु भिन्नरीत्या लेखन्ति। अधुना तु सङ्ख्या यदा लेखिष्यामि। संस्कृते वा? आम् आम्। संस्कृते तु भिन्नरीत्या अस्ति किल। तर्हि न जानामि, अहं तु एतावता एतदेव जानामि स्म। अस्तु, कदाचित् हा, तत् न पश्चात् मह्यं विलिख्य प्रेषयन्तु, ममपि परिचयः अस्य। अष्टाध्याय्यं पश्यतु महोदय एकवारं तत्र हा, अष्टसङ्ख्या भिन्नरीत्या लेखिष्यामि। प्रवृद्धिरादैच् इत्यत्र पश्यन्तु। हा, हा, एवं एवं सम्यक् सम्यक् लिखन्ति सम्यक्, किल। किञ्चिदेव भेदः अस्ति, बहु हा भेदः। अस्तु। अतः एव तत् भ्रमः जायते तत्र हा, एवमपि किमस्ति। केचन एवम् एवं हा कुर्वन्ति। तत् एवं लिखामि अहं तु एवं लिखामि। तत्तु भिन्नरीत्या अस्ति। एतदपि प्रसिद्धमेव, परन्तु अद्यतन तत् उभयथा लिख्यते। अस्तु अस्तु। एवं नवकृते अपि भेदः अस्ति। एकं तु अत्र पश्यन्तु, एतदस्ति खलु, एवमपि हम्म। लिखन्ति। हाँ नव केचन संख्या। एकम् एतस्य विपरीतम् एवं नव, एतदपि हाँ नव अस्ति। सत्यं सत्यं। पुनः एतदपि नव अस्ति, पश्यन्तु, एवं कृत्वा उपरि एवं स्थापितम् इति आगच्छति, एवं स्थापितम् इति एवं वा? अस्तु अस्तु। वैविध्यमस्ति। अस्तु। अस्तु अस्तु। हम्म। अग्रिमं सूत्रं पठामः वा मान्यः? समयः अस्ति वा महोदय। हा, हा, किञ्चित् हाँ भवन्तः यथा कुर्मः। वदन्ति। लघुसूत्रमेव अस्ति हा, किल। अस्तु कर्मण्यज्ञाख्यायाम् इत्यस्ति। कर्मण्यज्ञाख्यायाम्, कर्मणि इति, तत्र सप्तमी विभक्तेः एकवचनान्तम् अस्ति। अज्ञाख्यायाम् इति अपि सप्तमी विभक्तेः एकवचनान्तम् अस्ति। अग्नेः आख्या, अग्न्याख्या, तस्याम् अग्न्याख्याया, आख्या नाम संज्ञा। तदेव तत्र कर्मणि हनः इत्यतः कर्मणि अनुवर्तते। क्विपः अनुवृत्तिरस्ति, ब्रह्मभ्रूणवृत्तेषु क्वित्यतः अग्नौ चेः इत्यतः चेः इत्यनुवर्तते, धातोः प्रत्ययः परश्च भूते। एते अधिकाराः अत्र आयान्ति। सूत्रस्य अर्थं पश्यामः। कर्मण्युपपदे यत्किमपि कर्म उपपदमत्र भवेत्, कर्मण्येव
कारके। हम्म, पश्यन्तु, एतेन सूत्रेण कः प्रत्ययः क्रियते? क्विप्। क्विप् कीदृशः प्रत्ययः? कृत्। कृतः प्रत्ययाः कस्मिन् अर्थे भवन्ति? प्रसिद्धार्थः कः? उत्सर्गः कर्तृर्थे भवन्ति। कर्त्रर्थे भवन्ति। कर्तरीकृत्। कर्तृर्थे भवन्ति, परन्तु प्रकृते एषः क्विप् कर्मार्थे अपेक्षितः। अतः कर्मणि इति पृथक्तया अत्र ग्रहणं कृतम्। तर्हि कर्मण्युपपदे कर्मण्येव कारके, नाम अधुना कर्तृकारके न भविष्यन्ति। भवति एषः प्रत्ययः, एषः अपवादः अस्ति। एषः प्रत्ययः कर्मकारके भवति। चिनोतेः क्विप् स्यात् इति। भूतकालार्थः तु भवत्येव। अज्ञाधारस्थलविशेषस्य आख्यायाम् इति। नाम अग्नेः यः आधारः, यथा स्थण्डिलं कुण्डम् अग्निकुण्डं वा, यत्र अग्निः स्थाप्यते, तादृशस्थलः, तादृशस्थलं, तादृशस्थलविशेषः यः, तस्य आख्यायां, नाम तादृशस्थलविशेषः यदा विवक्ष्यते अथवा तस्य तत्र संज्ञा उच्यमाना भवति इति। तद् उदाहरणेन इतोपि स्पष्टीभविष्यति। हम्म। श्येन इव चितः। श्येन चित्। हम्म। तर्हि प्रकृते चिय चयने इति धातोः कर्म अस्ति श्येन, येन सह अत्र सादृश्यम् उच्यमानं वर्तते इव शब्देन। हम्म। तर्हि श्येन चित्, प्रकृते श्येन इति कर्म उपपदमेव अस्ति। हम्म। कर्मणि शेन प्रयुक्तः। कर्मणि शेन प्रयोगः। कर्मणि प्रयोगः। ओ, कर्मणि प्रयोगः अस्ति, अस्तु। यथा चितः इति विग्रहे चितः इति तप्रत्ययेन अस्तु अस्तु। कर्म परन्तु उक्तम् कर् अभवत्। परन्तु कर्मकारकं नास्ति किल? करणकारकम्। कारकमेव। श्येन, श्येनः, श्येनौ, श्येनाः। अकारान्त पुल्लिङ्गशब्दः। कश्चन पक्षी भवति, श्येन पक्षी। एषा तृतीया नास्ति। श्य शब्दस्य तृतीया नास्ति एषा। ओ श्येनः इव प्रथमा विभक्तिः अस्ति। ओ, शेन इति प्रथमा विभक्ति अस्ति हा। महोदय। अस्तु अस्तु, अहं श्येनः क्षम्यताम्। इति एकः पक्षी भवति, गरुडा, गरुडवत्। गरुडः एव प्रायः। इव चितः। चितः इत्यत्र क्तप्रत्ययः कर्मार्थे वर्तते, अतः एतेन कर्म उक्तं भवति। अतः उक्ते कर्मणि तु द्वितीया न भवति, प्रथमा एव भवति। अतः श्येनः इति अस्ति अत्र प्रथमः विग्रहः तथा कृतः। श्येनम् इव चितवान्, तथा विग्रहं कर्तुं न शक्नुमः, यतोहि अत्र एषः क्विप् प्रत्ययः कर्मकारके अस्ति। श्येनमिव चितवान् इति यदि कथयिष्यामः तर्हि चितवान् इत्यत्र तु तव तु प्रत्ययः अस्ति खलु। तर्हि क्विप् प्रत्ययः कर्तृर्थे भविष्यति। तव तु प्रत्ययः कर्तृर्थे भवति, अतः तथा विग्रहः न क्रियते। श्येन इव चितः। हम्म। कः? अज्ञाधारस्थलविशेषः। तादृश अज्ञाधारस्थलविशेषः श्येन चित् भवति। श्येन सुचित्, ची इति धातोः कर्मण्यज्ञाख्यायाम् इत्यनेन क्विप् प्रत्ययः भवति, सर्वलोपः भवति। श्येन चि क्विप्, क्विपः सर्वलोपानन्तरं ह्रस्वस्य धातोः इत्यनेन श्येन चित् इति सिद्धं भवति इति। तर्हि अर्थः कः? नाम अग्नेः आधारविशेषः
नाम तस्य एवं तत्र पक्षद्वयम् इव एवम् अस्ति तादृशं तद् अग्निकुण्डम् अस्ति तथा तस्य आकृतिः वर्तते शेनाकृतिः तस्य अग्निकुण्डस्य वर्तते यत्र अग्निः स्थापनीयः अग्नेः आधेयभूतः अग्निः स्थापनीयः तमग्निं संस्थाप्य यागकर्म करणीयम् अतः शेनचित् इति कश्चन कर्ता नास्ति कर्तृर्थे अत्र प्रत्ययः नास्ति शेनचित् इति तत्र कर्म अस्ति यागादिक्रियाणां कर्मरूपम् अत्र अस्ति तादृशाख्यायाम् अत्र क्विप् भवति इति भावः महोदय तद् न अवगतं मया। अ, कर्मार्थे कथमस्ति एकवारं पुनः वदति वा? नाम कर्म शेन इव चितः यः अज्ञाधारस्थलविशेषः न, शेन इति द्वितीया विभक्ति किमर्थं नास्ति? कर्मकारकम् इति उक्तं किल? कर्म उपपदमेव एतत् परन्तु कर्मणि द्वितीया एव सम्भवति इति नास्ति खलु कर्म यदि अनुक्तम् अस्ति तर्हि तु तत्र प्रथमा अपि सम्भवेत् खलु आ, कर्मणि कर्म उपपदे यदि उक्तम् कर्मणि अस्ति एव इति कर्मणि उपपदे कर्म एव कारके इति कारके उक्तम्। अस्तु, तर्हि कर्मणि उपपदे। अस्तु शेन इति कर्म उपपदम् अस्ति अस्तु। चितः इति चितः इति क्रिया अस्ति खलु क्तान्तक्रिया हम्म, सत्यं। क्तप्रत्ययान्तक्रियया शेनः उक्तः अस्ति अस्तु। उक्ते कर्मणि द्वितीया न भवति उक्ते कर्मणि तु प्रथमा भवति अनुक्ते कर्मणि एव द्वितीया भवति कर्मणि द्वितीया इत्यनेन सत्यं, तत्तु असत्यम् अनुक्ते इति। कर्मणि तु प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रप्रथमा इत्यनेन प्रथमा एव भवति अतः शेनः इत्यत्र अं न श्रूयते अतः कथम् एतत् कर्म उपपदम् इति न शङ्कनीयम् अस्तु, परन्तु चितः इत्यनेन तत्र कर्म यदि चितवान् इति लिखति। चितवान् इति यदि कुर्मः तर्हि तु शेनम् इति भवेत् खलु हा, तत्तु परन्तु समीचीनं किल? चितवान् इति यदि विग्रहं कुर्मः तर्हि चितवान् इत्यत्र प्रत्ययः कः तवतु तव तु प्रत्ययः तवतु अस्ति। अस्तु। प्रत्ययः भूते कर्तरि भवति कर्त्रर्थे भवति ओहो, एवं तर्हि वा? एषः क्विप् अपि कर्त्रर्थे स्यात् इति हम्म। अनापत्तिः इति अत्र अनिष्टापत्तिः हा, अत्र तु प्रत्ययः क्विप्रत्ययः कर्मणि एव भवतु इति उक्तं किल? आमां तत् सूत्रे एव उक्तं कर्मण्यज्ञाख्यायाम् अस्तु, तर्हि कर्मणि एव भवति इत्युक्ते तत्र कृत् प्रत्यय एव भवितुमर्हति इति विवक्षा अस्ति वा? चितः इति तु त प्रत्ययः अस्ति किल? स तु विग्रहे हा। परन्तु अ, क्विप् प्रत्ययः कर्मार्थे भविष्यति कर्तरि कृत् इति यद् पूर्वमुक्तं mhm। इति कर्तृर्थे न भविष्यति तस्य अपवादः एषः ओ, अस्तु अस्तु अस्तु। अतः शेनचित् इति चयनक्रियायाः कर्ता नास्ति परन्तु केनचन अग्नेः आधारविशेषः यः अस्ति तस्य आकृतिः शेनपक्षिणः आकृतिः यथा भवति तथा सा आकृतिः चिता अस्ति अग्निकार्यार्थं यागकार्यार्थम् अतः तादृश अज्ञाधारस्थलविशेषः शेनचित् इति उच्यते कर्मरूपः सः स्थलविशेषः न तु कर्तृरूपः क्विप् प्रत्यय कुत्र भवति? ची धातुतः भवति किल आम् महोदय? आम् श्येन इति उपपदे हा, ची ची धातु। धातुः क्विप् भवति तस्य सर्वलोपः अस्तु स च कर्मार्थे भवति कर्तृर्थे न भवति अपवादः एषः अस्तु अस्तु। ओके, शून्यं। एवं खलु अवगम्यते मन्यः ईषत् स्पष्टता नास्ति, शृणोमि महोदय एकवारं तत्र। अस्तु चिन्ता नास्ति पुनः अपि यदि प्रश्नाः स्युः वदन्तु तर्हि अद्य एतावत् पर्याप्तम् आम् आं महोदय, समीचीनम्। समीचीनं तर्हि अग्रिमे पाठे वयम् अग्रिमं सूत्रं पश्यामः इतोपि यत्र सिद्धान्ताः सन्ति भवन्तः एतावता
दृष्ट्वा यान्तु अग्रे पुनः पठिष्यामः अत्र। मङ्गलम्। ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरतिवन्तोऽष्टुय्यमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्य अस्माकं क्रमे द्वासप्ततितम एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थितः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः। नमो नमः। शुभदिनम्। धन्यवादः।